इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा तत्कीर्तिश्छिन्न संशयः। स्वक्षः इति शोभने अक्षिणी अस्य इति स्वक्षः। अशधातोः क्षि प्रत्यये अक्षि शब्दः भवति। सुन्दरे अक्षिणी रमणीये अक्षिणी अस्य भगवतो वर्तेते इत्यभिप्रायेण बहुव्रीहि समासं कृत्वा स्वक्षः इति शब्दः षच् प्रत्ययान्त शब्दः भवति। स्वक्षाय नमः। अनन्तरं स्वङ्गः इति तत्रापि पूर्ववदेव शोभनान्यङ्गानि अस्य भगवतो वर्तन्ते इति स्वङ्गः। शोभनानि सुन्दराणि अङ्गानि अस्य वर्तन्ते इति भगवतः अशरीरस्यापि शरीरवत्वम् आरोप्य सर्वोऽप्ययं व्यवहारः प्रवर्तते स्तुत्यर्थम् इति तु न विस्मर्तव्यम्। स्वङ्गाय नमः। अनन्तरं शतानन्दः इति आ उपसर्गपूर्वक नन्दधातोः घञि प्रत्यये आनन्दः इति शब्दो भवति। आनन्दशब्दस्य अर्थस्तु प्रसिद्धः। शतम् आनन्दः अस्य इति शतानन्दः इति। यद्यपि भगवतः आनन्दः एकरूपः एकविधश्च अथापि सर्वेऽप्यन्ये आनन्दाः तस्मिन् एकरूपे भगवत् स्वरूपानन्दे अन्तर्भवन्ति इत्यभिप्रायेण शतानन्दः इति भगवान् कीर्त्यते। अत्र शतशब्दस्तु बहु इत्यर्थे बहुविधाः आनन्दाः। तत्र शतम् इति संख्यायां तात्पर्यं नास्ति। अनन्तविधाः आनन्दाः अस्मिन्नेव केवलस्वरूपानन्दे अन्तर्भवन्ति इत्यभिप्रेत्य शतानन्दः इति शब्दो जायते। शतानन्दाय नमः। अनन्तरं नन्दिः आनन्दस्वरूपत्वान् नन्दिः। नन्दधातोः इन् प्रत्यये भावे इन् प्रत्ययः आनन्द इत्येव अर्थः। नन्दिः इति नन्दये नमः। नन्दिः नन्दी नन्दयः इति शब्दो भवति। तस्मात् नन्दये नमः इति प्रयोक्तव्यम्। ज्योतिर्गणेश्वरः इति एकं पदम् एकं नाम इति वा पदं तु भिन्नमेव परन्तु नाम एकम् इति वा अथवा भिन्नमेव नाम इति वा द्वेधा वर्तते। ज्योतिर्गणेश्वरः इति ईशधातोः वरच् प्रत्यये ईश्वर शब्दः बहुवारम् उक्तः। ज्योतिर्गणेश्वरो नाम ज्योतिर्गणस्य ईश्वरः ज्योतिर्गणेश्वरः इति एकमेव पदम्। अथवा ज्योतिस्वरूपः गणानाम् ईश्वरः गणेश्वरः गणेश्वरस्वरूपश्च इति पृथक् नाम। तदपेक्षया एकनामत्वेन ग्रहणम् उचिततरम् इति भाति। तर्हि सत्यं पदमपि भिन्नं कर्तव्यं नास्ति। एकमेव पदं भवतु। ज्योतिर्गणस्य ईश्वरः ज्योतिषः ईश्वरः ज्योतिषाम् ईश्वरः ज्योतिषां गणः ज्योतिर्गणः ज्योतिर्गणस्य ईश्वरः ज्योतिर्गणेश्वरः इति सम्यक् अस्ति। तथैव वक्तुम् उचितम्। द्युत धातोः इसिन् प्रत्यये ज्योतिष शब्दः गण्यते इति गणः गणसंख्याने इति धातुः। ज्योतिषां गणः ज्योतिर्गणः ज्योतिर्गणेश्वराय नमः। अतः ज्योतिषे नमः गणेश्वराय नमः इति पृथक् नापेक्ष्यते। ज्योतिर्गणेश्वराय नमः इत्येकमेव पर्याप्तम्। विजितात्मा इति ततः परं कुत्रचित् विदितात्मा इत्यपि पाठो वर्तते। विजितात्मा इत्येव स्वीकुर्मः। वि पूर्वक जयधातोः जी जये इति धातोः कर्मणि कत प्रत्यये विजितः इति भवति। विजितः विजितो आत्मा यस्य सः विजितात्मा। आत्मशब्देन मनः गृह्यताम्। तर्हि येन मनोजयः कृतः मनोवृत्तीनाम् उपरि जयः प्राप्तः येन सः विजितात्मा इति भगवन्नामत्वेन भगवान् स्तूयते। विजितात्मने नमः। अनन्तरम् अविधेयात्मा वि उपसर्गपूर्वक धान्य धातोः यत् प्रत्यये विधेयः इति भवति शब्दः। ततः परं नञि समासं कृत्वा अविधेयः कस्यापि अनधीनः भवति भगवान् इति। वयं सर्वे विधेयाः कस्यचिदन्यस्य आज्ञाम् अनुसृत्य प्रवर्तमानाः भवामः इति कृत्वा वयं विधेयाः। भगवतः अपेक्षया तदुपरि
भगवन्नियन्त्रणाय शक्त्यन्तरं नास्ति इति कृत्वा सर्वशक्तस्य अन्यविधेयत्वं नास्ति इत्यभिप्रायेण अविधेयः इति भगवान् स्तूयते। अविधेयः आत्मा स्वरूपं यस्य सः अविधेयात्मा। अविधेयात्मने नमः। सत्कीर्तिः इति ततः परं तती कीर्तिः यस्य सः सत्कीर्तिः। तती इत्यस्य विद्यमाना इत्यर्थः, क्षयरहिता इत्यर्थः। तर्हि तादृशी कीर्तिः सत्कीर्तिः इति, अथवा सदित्यस्य शोभनम् इत्यर्थः। शोभना कीर्तिः, पुण्यकीर्तिः इत्युच्यते, समीचीना कीर्तिः। यतः कुप्रसिद्धिरप्यस्ति लोके। प्रसिद्धिस्तु द्वेधा भवति, कुप्रसिद्धिः सुप्रसिद्धिश्च। तत्र सुप्रसिद्धिः इत्यर्थे, सुप्रसिद्धः इत्यर्थे तत्कीर्तिः इति भगवान् स्तूयते। तत्कीर्तये नमः इति। छिन्न संशयः इति अन्तिमं नाम। छिद धातोः कर्मणि कृतप्रत्यये छिन्नः इति शब्दः। तम् उपसर्गपूर्वक शीन् धातोः एरच् प्रत्यये संशयः इति शब्दः। छिन्नाः संशयाः यस्य सः छिन्न संशयः। यस्य भगवतः सर्वज्ञत्वात् संशयस्य प्रसक्तिरेव नास्ति इति कृत्वा, यद्यपि संशयः आसीत् अनन्तरं छिन्नः इत्यभिप्रायो नास्ति, कदापि संशयः भगवतः नासीत्, नास्ति, न भविष्यति च इति छिन्न संशयः इति भगवान् स्तूयते। छिन्न संशयाय नमः इति।